प्रपद्ये स्वप्रपद्ये भूर्भुवस्वप्रपद्ये ब्रह्मकोशं प्रपद्ये अमृतं प्रपद्ये अमृतकोशं प्रपद्ये चतुर्जालं ब्रह्मकोशं यं मृत्युर्नावपश्यति तं प्रपद्ये देवान् प्रपद्ये देवपुरं प्रपद्ये परीवृतो बलीवृतो ब्रह्मणा वर्मणाः तेजसा कश्यपस्य यस्मै नमत्तच्छिरो धर्मो मूर्धानाम् ब्रह्मोत्तरा हनुर्यज्ञोधरा विष्णुरो हृदयगुं संवत्सर प्रजननमश्विनौ पूर्वपादावत्रिर्मध्यम् मित्रावरुणावपरपादाग्निपुच्छस्य प्रथमम् काण्डम् तत इन्द्रस्ततः प्रजापतिरभयम् चतुर्थगुम् स वा एष दिव्यश्याक्वरशिशुमारस्तगुम् हय एव वेदापपुनर्मृत्युम् जयति जयति स्वर्गल्लोकन्नाध्वनि प्रमीयते नाग्नौ प्रमीयते नाप्सु प्रमीयते नानपत्य प्रमीयते लघ्वान्नो भवति ध्रुवस्त्वमसि ध्रुवस्य क्षितमसि त्वम् भूतानामधिपतिरसि त्वम् भूतानागश्रेष्ठोऽसि त्वाम् भूतान्युपपर्यावर्तन्ते नमस्ते नमः सर्वन्ते नमो नमः शिशुकुमाराय नमः।